अविश्रान्तं तिष्ठन्न कृतकवचः कन्दरपुटी कुटीरान्तः प्रौढां नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमोवेतण्डेन्द्रं तव चरण कण्ठीरवपतिः पुरस्तात् कामाक्षि प्रचुररस माखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः चमत्कृत्या शङ्के चरणयुगले चाटुरचनाः सरोजं निन्दन्ती नखकिरण कर्पूरशिशिरा निषिक्ता मारारेः मुकुट शशिरेखा हिमजलैः स्फुरन्ती कामाक्षी स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत् संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षी स्मरहरमनोमोहनजपः पटीयान्नः पायात् पदनलिन मञ्जीरनिनदः वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानद्यन्ते नलिनभवनारायणमुखाः प्रणामोद्यद्बृन्दारकमुकुटमन्दारकलिका विलोलल्लोलम्बप्रकरमयधूमप्रचुरिमा प्रदीप्तः पादाब्जद्युतिविततिपाटल्यलहरी कृशानुः कामाक्ष्याः मम दहतु संसारविपिनम् वलक्षश्रीर्ऋक्षाधिपशिशुसदृक्षैस्तव नखैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षी क्षपितभवं संक्षोभगरिमा वचो वैचक्षण्यं चरणयुगलीपक्ष्मलयताम् समन्तात् कामाक्षि क्षततिमिर सन्तानसुभगान् अनन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अहन्तायाहन्ता मम जडिमदन्तावलरिपुः विभिन्तां सन्तापं तव चरण चिन्तामणिरसौ दधानो भास्वताममृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषि कामाक्षि भजतां तमः केतुर्मातस्तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभव मुख्यानसुलभ प्रदानाद्दीनानाममरतरु दौर्भाग्यजननीं जगज्जन्मक्षेमक्षयविधिषु कामाक्षिपदयोः धुरीणामीष्टे कस्तव भणितुमाहो पुरुषिकां जनोऽयं सन्तप्तो जननि भव चण्डांशुकिरणैः अलब्ध्वैकं सीतं गणमपि परज्ञानपयसः तमो मार्गे पान्थस्तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरण चीनांशुकमयं
वितानं बिभ्राणे सुरमुकुटसङ्घट्टमसृणे निजारुण्यक्षौमाः तरणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरण माणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुणादित्यकिरण श्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्राशामापूरयति यदसौ ध्वान्तमखिलं धुनीते दिग्भागानपि च महसा पाटलयते महाभाष्यव्याख्यापटुशयनमारोपयति वा स्मरव्यापारेर्ष्यापि शुननिटिलं कारयति वा द्विरेफाणामध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्कर्षणवशात् सतां चेतः क्षेत्रे वपति तव कामाक्षि चरणो महासंवित्सस्य प्रकरवर बीजानि कृषिकः दधानो मन्दारस्तबकपरिपाटीं नखरुचा वहन्दीप्ताशो नाङ्गुलिभिरपि चाम्पेयकलिकाः अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणो विकासी वासन्तः समय इव ते शर्वदयिते नखांशुप्राचुर्यप्रसृमर मराळालिमहितः स्फुरन्मञ्जीरोद्यन्मरकतमः शैवलयुतः भवत्या कामाक्षि स्फुटचरणपाटल्यकपटः न दशो नाभिख्यो न गपतितनूजे विजयते धुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासं व्यासङ्गं विदधदपराधीनमनिशं नखेन्दुज्योत्स्नाभिः विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्रायद्रुह्यत्यसलगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ताशोणिम्नाचरणकिरणानां तव शिवे समिन्धाना सन्ध्यारुचिरचलराजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मरलानां शङ्के मसृणगतिलालित्यसरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकम् दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजाधीशश्लाघाविधिषु विदधद्भिर्मुकुलतां रजोमिश्रैः पद्मैर्नियतमपि कामाक्षिपदयोः विरोधस्ते युक्तो विषमशर वैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचनौ विपन्नानां श्रीमन्नलिनमसृणौ शोणकिरणौ
मुनीन्द्राणामन्तःकरणचरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्याः दुरितहरणौ नौमि शरणौ परस्मात् सर्वस्मादपि च परयोः मुक्तिकरयोः नखश्रीभिर्ज्योत्स्नाकलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिततयोः निरस्तप्रोन्मीलन्नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदम् मृदिम्ना शोणिना भगवति दधाते सदृशताम् वने पूर्वस्येच्छा सततमवने किं तु जगतां परस्येत्थं भेदस्फुरति हृदि कामाक्षि सुधियाम् कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या तेषो नच्छविरपि च कामाक्षिचरणौ मनीषानैर्मल्यं कथमिव नृणां मां सलयते चलत्तृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्त्वा तान्तः परमशिववामाक्षि परवान् तितीर्षुर्कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विसुष्यन्त्यां प्रज्ञासरितदुरितग्रीष्मसमय प्रभावेण क्षीणे सति मम मनः केकिनिषुचा त्वदीयः कामाक्षि स्फुरितचरणाम्भोदमहिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभीसिं निचरण प्रदीपे प्राकाश्यं दधति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरि विघूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति शुक्तिर्नखकिरणमुक्तामणिततेः विपत्पाथो राशौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षि ध्रुवमलघुवन्निर्भववने मुनीनां ज्ञानाग्नेः हरनिरयमङ्घ्रिर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्रीसुललितविपञ्चीकलरवैः भवत्याभिन्दानो भवगिरिकुलं जृम्भिततमः वलद्रोही मातश्चरणपुरुहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसत् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकश्चर्यकरणम् कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापारप्रकटनकलाकौशलविधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्यः कामाक्ष्याः चरणपरमेष्ठी विजयते भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे
हृदयमुकुरे निर्मलरुचि प्रसन्ते निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिषमितममता बन्धतमसः यतन्ते कामाक्षी प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामप्यम्बस्मरणसमये त्वश्चरणयोः भ्रमन्मन्थक्ष्मा भृद्घुमुघुमित सिन्धुप्रतिभटाः प्रसन्नाः कामाक्षी प्रसभमघरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाः भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विदधदपि कामाक्षिचरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां यत्यसलगति वार्तास्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजन सम्मोदजननी सरागव्यासङ्गा सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणम् रणन्मञ्जीराते चरणयुगळी नर्तकवधूः परिष्कुर्वन्मातः पशुपतिकपर्दं चरणराट् पराचां हृत्पद्मं परमभणितीनां च मुकुटं भवाख्ये पाथेधौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषित पाथोजमहिमा प्रसूनैः सम्पर्कादमरतरुणीकुन्तलभवैः अभीष्टानां दानादनिशमपि कामाक्षि नमतां स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यः विनिक्षिप्तं स्वस्मिन्निजजनमनोरत्नमनिशं सरागस्योद्रेकात् सततमपि कामाक्षिरुचिरां किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वारुन्धीधाः चरणयुगली पञ्जरपुटे धुनानं कामाक्षि स्मरणलव मात्रेण जडिम ज्वरप्रौढिं गूढस्थितिनिगमनैः कुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः
चिरादन्विष्यन्तस्तव चरण सिद्धौषधमिदं रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागेराकेन्दुप्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमधनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननिते प्रकामं कामाक्षि त्रिपुरहर वामाक्षि रमतां शिवे संवित्पाशैः शशिशकलचूडप्रियतमे शनैर्गत्या गत्याजितसुरवरेभे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगले सदा बद्धुं चित्तप्रमदकरियूथं दृढतरम् यशस्सूते मातर्मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति ते किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मनीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्गे धृतरसमरन्दा कवयतां परीपाकं धत्ते परिमलवती सूक्तिनलिनी पुरामारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां यस्य त्वयि तुहिनशैलेन्द्रतनये परं तत्कामाक्षी स्फुरतु तरसा कालसमये समायाते मातर्मम मनसि पादाब्जयुगली पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिबृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याः चरणललिनस्तोत्रशतकम् जपेन्नित्यं भक्त्या निखिलजगदाह्वादजनकम् स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया।